क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः भज गोविन्दं भज गोविन्दं गोविन्दं भज ऊठमते गोविन्दं भज सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति ृङ्करणे अग्रे वह्निः पृष्टे भानु रात्रौ सुबुकसमर्पितजानुः करतलभिक्षः तरुतलवासः तदपि न मुञ्चत्यापासः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते यावद्वित्तोपार्जनसक्तः तावन्निजपरिवारो रक् पश्चाधवती जेहे वार्ता पृछति कोपि न गेहे भज गोविंदम भज गोविंद गोविंदम भज मूठमे गोविंदम भज मूठमे जटिलो मुण्डीलुञ्छसितकेशः काशायाम्बर बहु कृतवेशः पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहु भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते भगवद्गीता किञ्चिदधीत गङ्गाजललवकर्णिका पीता सकृदपि यस्य मुरारिसमर्च तस्य यमः किं कुरुते चर्चां भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं रुद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चति यासापिण्डं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः परे ब्रह्मणि कोऽपि न सक्तः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते गो पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चति आसामर्षं तदपि न मुञ्चति आसा आसामर्षं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो जाते तत्त्वे क संसारः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते नारीस्तनभरनाभिदेशं दृष्ट्वा मागामोहावेशम् एतन्मां सवसादिविकारं मनसि विचिन्तय वारं वारं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते अस्त्वं कोऽहं कुत आयातः कामे जननि कोमे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते गो गेयं गीतानामसहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय चवित्वं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति केहे। गतवति वायो देहापाये भार्या बिभ्यति तस्मिन् काये भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते सुखतः क्रियते रामा भोगः पश्चात् शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते गो रद्ध्याकर्पटविरचितकन्दः पुण्या नाहं न त्वं नायं लोकः तदपि किमर्थं क्रियते शोकः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते कुरुते गङ्गासागरगमनं रतपरिपालनमथवादानं ज्ञानविहीनक सर्वमतेन ो न भवति जन्म स तेन भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते